श्रीकृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीमद्भागवते महापुराणे तृतीयस्कन्धे अथैकविंशोऽध्यायः। विदुरुवाच स्वायम्भुवस्य च मनोर्वंशा परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जगपतुः सप्तदीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कदिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मान् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्या च मानवीं मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुभं शुशं तावत् प्रसन्नो भगवान् पुष्कराख्याकृते युगे दर्शयामास तां छत्या शाप्तं ब्रह्मा दधद्वपुः शतं विरजमर्काभं सित्पद्मोपलस्रजं स्निग्धनीलालकभ्रात वक्त्राजं विरजोम्बरं किरीटिनं कुण्डिलं शङ्खचक्र गदाधरं श्वेतोत्पलक्रीडनकं मनःस्पर्शस्मितेक्षणं विन्यस्तच्चरणाम्भोजमंसदेशे गरुत्मतः दृष्ट्वा खेवस्थितं वज्रः श्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्धा चितौ लब्धो मनोरथः गीर्भिस्त्वभ्य गृणात् प्रीतिस्वभावात्मा कृताञ्जलिः। ऋषिरुवाच जुष्टं बताद्याखिलसत्वरासे संसिध्यमक्षुणोस्तव दर्शनात्रः यद्दर्शनं जन्मभिरीड्यशद्भिराशासते योगिनुरूढयोगा एमायाते हतमेधसत्त्वत्पादारविन्दं भवसिन्धुपोतम् उपासते कामलवाय तेषां राशिष कामान्निर्ये स्युः तथा जजाहं परिबोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशया कामतुदान्द्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकाः किलायं कामहतोऽनुबध्या अहं च लोकानुगतो वहामि बलिं च शुक्ला निमिषाय तुभ्यं लोकस्य लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणादपत्रं परस्परं तद्गुणवादसीधु पुयूषनिर्यापितदेहधर्मा न तेजराक्षभ्रमिरायुरेषां त्रयोदशारं त्रिशतं सृष्टिपर्वा षण्मेन्ययन्तक्षति यत्तृणाभे करालस्रोतो जगदाक्षिधावत् एकः स्वयं सञ्जगतः शिक्षया द्वितीयान्नतियोगमायया सृज्यस्यतः पासि पुनर्दशिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतद्वदाधीश पदं तवीप्सितं येन माया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्वपि यर्हि माया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरितक्रियार्थं स्वमायावर्तितलोकतन्त्रं नमाम्यभीक्षणं नमनीयपाद सरोजमल्पीयसिकामवर्षं ऋषिरुवाच इत्यप्यलीकं प्रणतोऽब्जनाभस्मावभासे वजसामृतेन सुपर्णपक्षोपरिरोचमाना प्रेमस्मितोद्वीक्षणविभ्रमद्भ्रू श्रीभगवानुवाच विदित्वा तं चैत्यमे पुरैव समयोजितयत् यदर्थमात्मनीमैवस्तैवाहं समर्जितः न वै जातु मृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विदेष्वतितरां मयि सङ्गृहीतात्मनां प्रजापतिसुता शाम्नां मनुर्विख्यातमङ्गलः ब्रह्मवर्तं योऽधिवसनं शास्ति सप्तार्णवां महीं स चेह विप्रराजर्षिर्महिष्या शतरूपया आयास्यासीद् दिक्षुस्त्वां परश्वो धर्मकोविदः आत्मजामसितापाङ्गीं वयः शीलगुणान्वितां मृगयन्तीं पतिं दास्यत्यनुरूपायते प्रभो समाहितं ते हृदयं यत्रे मानपरिवत्सरान् सा त्वां ब्रह्मनृपवधूः काममासु भजिष्यति यद् आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषियाः आध्यास्यत्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय
निदेशम उसत्तमः मयि तीर्थीकृताशेष क्रियार्थो मां प्रपश्यसे कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं सहजगद्रक्षास्यात्मनि चापि मां स्वाहां स्वांसकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहितां मैत्रेय उवाच एवं तमनुभास्याथ भगवान् प्रत्यग्रजः जगाम बिन्दुसरसा सरस्वत्या परिश्रितात् निरीचितस्तस्य यदयावशेष सिद्धेश्वराभिष्टुतिसिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षै रुच्चारितं स्तोत्रमुदीर्णसाम अधसंप्रस्थिते शुक्ले करदमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुष्यन्द्यनमास्थाय सातकौम्भपरक्षितम् आरोप्य स्वां दुहितरं सभार्या पर्यटन्महीं तस्मिन् सुधन्वहनि भगवान् यत् समादिशद उपायादा समर्पदं मुने शान्तव्रतस्य च यस्मिन् भगवतो नेत्रान् पतन्यश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नर्पितया वृषं तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालै कूजत् पुण्यमृगद्विजैः सर्वतुर्फलपुष्पाढ्यं वनराजिश्रियान्वितं मत्तदुजिगणैरधिष्ठं मत्तभ्रमरविभ्रमं मत्तबहिर्नटाटोपमाह्यन्तमत्कोकिलं कदम्बचम्पकशोककरकञ्जबकुलाशनैः कुन्दमन्दारकुटजैर्युतोपैरलङ्कृतं कारण्डवैः प्लवैर्हंसैः कुरजरैर्जलकुक्कुटैः सारसैश्चकवाकैश्च चकोरैर्वरुकूजितं तथैव हरिणैः क्रोडैः स्वाविदगवयकुञ्जरैः गोपुच्छैर्हरिभिरैर्मरकैर्नकुलैर्नाभिर्वृतं प्रविश्य तत्तीर्थवरमादिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नादिछामं भगवता स्निग्धापाङ्गावलोकनात् तद्वया हृदमृता कलापीयूश्रमेण च प्रांशुं पद्मपलासाक्षं जटिलं चीरवाशिषम् उपसंहृत्य मरिणं यथार्णं संस्कृतम् अथोट्टजमुपायातं नृदेवं प्रणतं पुरः सपरया पर्यगृह्णवत् प्रतिनद्यानुरूपया गृहीतार्णमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवानदादेशमित्याह स्वलक्षणया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते बधाय चासतं यस्त्वं हरे शक्तिर्हि पालिनीं योर्केन्द्विग्निर्द्रवायूनां यद्धर्मप्रचेतसां रूपाणि स्थानयाधस्ते तस्मै शुक्लाय ते नमः न यदा रथमास्थाय जैत्रं मणिगणार्पितं विस्फूर्जचण्डकोदण्डो रथेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्यं वेपयन्मण्डलं भुवः विकर्षणबृहतीं सेनां पर्यटस्य सुमानिवः तदैव सेतवः सर्वे वर्णाश्रम निबन्धनाः भगवद्रजिता राजन् विद्येरनवदस्युभिः अधर्मस्य समेधेते लोलुपैर्यकुशैर्निभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्षति अथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्वलीकेन प्रतिपद्यामहे हृदय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अधैकोनविंशपुष्पा श्रीगोविन्दार्पणमस्तु।